शुभाह्न मित्राणि, अहम सौम्यज्योति साहा उदयनाथ स्वयंशासित विज्ञान और प्रजुक्ति महाविद्यालये अहमस्मि संस्कृत विभागस्य अध्यापकः। अद्य अस्माभिः अधीष्यते लुट् लकारः। ये स्नातकोत्तर कक्षायां पठन्ति, स्नातकोत्तर द्वितीयवर्षीयानां छात्राणां तत्र 15 पत्ररूपेण व्याकरणम् अस्ति। तत्र सिद्धान्त कौमुद्याः भादिप्रकरणम् अत्र अस्ति। भादिप्रकरणे विभिन्नानां लकाराणां कथं रूपं सिद्ध्यति तस्मिन् विषये आलोचना वर्तते। प्रायशः लट् लकारस्य तथा लिट् लकारस्य विषये युष्माभिः तत्र प्रथमवर्षे अधीतं। द्वितीयवर्षे अन्येषां लकाराणां विषये अध्येतव्यमस्ति। तत्र अद्य अस्माभिः लुट् लकारस्य रूपाणि कथं सिद्ध्यन्ति तस्मिन् विषये अधीष्यते। आदौ अस्माभिः द्रष्टव्यं लुट् लकारस्य कानि रूपाणि भवन्ति। तत्र आदौ भविता, भवितारौ, भवितारः, भवितासि, भवितास्थः, भवितास्थ, भवितास्मि, भवितास्व, भवितास्मः। अर्थात प्रथम पुरुषे भविता, भवितारौ, भवितारः, एकवचने भविता, द्विवचने भवितारौ, बहुवचने भवितारः रूपं भवति। पुनश्च मध्यम पुरुषे एकवचने भवितासि, द्विवचने भवितास्थः, बहुवचने भवितास्थ एतादृशे रूपं भवति। अनन्तरम् उत्तम पुरुषे भवितास्मि एकवचने, द्विवचने भवितास्व, बहुवचने भवितास्म इत्थं रूपं भवति। तर्हि एतेषां रूपाणां सिद्ध्यर्थं का पद्धति वर्तते तस्मिन् विषये अस्माभिः आलोचयिष्यते। तत्र आदौ सर्वप्रथमं सूत्रं भवति अस्य रूपस्य अनद्यतने लुट्, अनद्यतने लुट्। एतत् सूत्रं भवति अष्टाध्याय्याः 3.3.15 सूत्रम् अनद्यतने लुट्, न अद्यतने अनद्यतने, न अद्यतने, न अद्यतने अनद्यतने। अद्यतनं नाम तत्र महाभाष्ये उक्तमस्ति अद्यतन शब्दस्य अर्थ अतिरात्रे, अतीतरात्रेः अंत्यभागेन आगामी रात्रेः आद्ययामेन सहितो दिवस अद्य। अतीतरात्रे अर्थात पूर्व रात्रेः अंतभागात् आरभ्य, अंतयामात् आरभ्य परस्मिन् रात्रेः प्रथमयामं यावत् दिवसेन सह यः अंश वर्तते स अंश भवति अद्यतन इति शब्दस्य अर्थ, अद्यतन इति शब्दस्य अभिप्राय। तो अस्मिन् काले यदि अस्मिन् कालस्य सूचनाय यदि भू धातोः प्रयोग भवति तर्हि किं लुट् लकारो न भवति अनद्यतने। अर्थात अद्यतन कालाभ्यन्तरे जा घटना न घटति तस्य अर्थे किं तत्र लुट् लकारो भवति। तदपि भविष्यति न तु भूतकाले, तदस्माभिः अग्रे अधीष्यते। तर्हि एतावत् अयम् अर्थः स्पष्टः भवति यत् अद्यतने न भवति तस्य कृते लुट् लकारो भवति। अनन्तरं यदा अस्माभिः अनुवृत्तिसूत्राणि अधीष्यन्ते अस्माकं किं तत्र सम्पूर्णसूत्रस्य स्वरूपम् आगमिष्यति। तर्हि अस्मिन् सूत्रे कानि अनुवृत्तिसूत्राणि भवन्ति तानि अस्माभिः अधीष्यन्ते। भविष्यति गम्यादय,
भविष्यति गम्यादय इति कश्चन सूत्रमस्ति। अस्मात् सूत्रात् भविष्यति इति पदस्य अनुवृत्तिर्भवति अस्मिन् सूत्रे। तर्हि अस्य सूत्रस्य अर्थो भवति अर्थात् सम्पूर्ण रूपं भवति आदौ भविष्यति भविष्यति अनद्यतने लुट् स्यात् भविष्यति। अत्र पश्यतु भविष्यति इत्यस्मिन् भविष्यत् शब्दस्य सप्तमी एकवचनम् अस्ति। अर्थात् तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रानुसारेण भविष्यति अग्रे यदि भविष्यत् कालः अस्ति भविष्यत् कालार्थे अनद्यतने न अद्यतने अद्यतन विषय यदि न भवति तर्हि धातोः लुट् लकारः स्यात्। तस्मिन् अर्थे धातोः लुट् लकारः भवति। यथा अस्माभिः यदि उच्यते श्वः वर्षा भविता अर्थात् श्वः वर्षा भविष्यति। अयं श्वः अद्यतन न भवति श्वस्तन विषयो भवति तस्मात् तत्र अद्यतन विषय न तिष्ठति अनद्यतन विषय आगच्छति तस्मात् तत्र लुट् लकारस्य प्रयोगो भवति। अनन्तरम् अस्माभिः अग्रे सरिष्यते। तर्हि अनद्यतने भविष्यति लुट् लकारो भवति अयं विषय अस्माकं पार्श्वे स्पष्टः। तर्हि यदि भूधातोः रूपम् अस्माभिः साध्यते तर्हि लुट् लकार आगच्छति। भूधातोः लुट् लकारे भू सत्तायाम् इति युष्माभिः प्रथम लकारे अधीतं लट् लकारे भू सत्तायां सत्वार्थे भूधातोः प्रयोगः भवति। भूधातोः लुट् लकारे कीदृशं रूपं भवति तस्मिन् विषये अत्र अस्माभिः आदौ पश्यन्तु। लुट् लकारो आगच्छति लुट् लकारस्य टकार इत् भवति तस्य लोपेन लोपः तस्य लोपः इति सूत्रेण टकारस्य लोपो भवति। उपदेशान्तं हल् हलन्तम् इति सूत्रेण तस्य इत् संज्ञा भवति अनन्तरं तस्य लोप इति सूत्रेण टकारस्य लोपः भवति। तर्हि तिष्ठति किं भू युक्त लु लु इत्यस्य उकारस्यपि लोपो भवति। केन सूत्रेण न उपदेशे अजनुनासिक इत् अर्थात उपदेशे अच् वर्णेषु कश्चन यदि अनुनासिको भवति तर्हि तस्य इत् संज्ञा भवति अनन्तरं तस्य लोपः इति सूत्रानुसारेण लोपो भवति। तर्हि भू युक्त ल इत्थं तिष्ठति ल अवशिष्ट तिष्ठति। इतीषां विस्तारेण कथयित्वा अस्माभिः संक्षेपेण अनुबन्ध लोपः इति अपि वक्तुं शक्यते। अनुबन्ध लोपः भवति तस्मात् ल अवशिष्टो भवति। तर्हि भूयुक्त ल इति एतादृशं रूपम् अस्माकं पार्श्वे अस्ति भूयुक्त ल। अनन्तरं किञ्चित् पृथक् सूत्रम् आगच्छति लस्य। लस्य वस्तुतः अयम् एतत् सूत्रम् अधिकारसूत्रम्। अधिकारसूत्रम् अधिकारो विषये युष्माभिः ज्ञायते। यतः अयं तु अत्यन्त साधारण विषय। एकस्य सूत्रस्य अभ्यन्तरे एकस्य सूत्रस्य अधीने कानिचन अन्यानि सूत्राणि वर्तन्ते। तेषां सूत्राणां कृते अयम् अधिकारी यः सूत्र स अधिकारसूत्र इति उच्यते। अर्थात् लस्य इति सूत्रस्य पश्चाद्भागे यानि सूत्राणि सन्ति
तेषु सूत्रेषु लस्य इति शब्दस्य अनुवृत्ति भवति क्रमान्वयेन तत्र प्रवेशो भवति अन्येषु सूत्रेषु। लस्य इति सूत्रस्य परवर्ती लस्य स्थाने किम् आदेशो भवति तत्र कथयति तिप्तस्झि तिप्तस् तिप् पृथक् कृत्वा लिखामि तिप्तस् झि सिप् थस् थ मिप् अनेन प्रकारेण अष्टादश प्रत्ययाः सन्ति युष्माभिः ज्ञायते तिप् प्रत्यय तिङ् प्रत्यय इति उच्यन्ते। तर्हि लकार स्थाने लस्य तिप्तस्झि सिप्तस्थ अनेन प्रकारेण अष्टादश लकाराणां किं तत्र आधारेण सूत्रं वर्तते तेषाम् आदेशो भवति लस्य इति। अत्र द्रष्टव्यं लस्य इत्यस्मिन् सूत्रे षष्ठी एकवचनं भवति। षष्ठी स्थाने योगा अर्थात् यस्मिन् पदे षष्ठी विभक्ति अस्ति तत् स्थाने इति उच्यते तस्य स्थाने किं तत्र येषाम् आदेशः कर्तुं निर्देशो वर्तते तेषाम् आदेशो भवति। अर्थात् तिप्तः आरभ्य तत्र अष्टादश लकाराणाम् अन्तिम अष्टादश प्रत्ययानाम् अन्तिम प्रत्यय किं तत्र भवति महिं महिं प्रत्ययस्य उ इति तीतः आरभ्य उतः तिङ् इति उच्यते तिङ् इति उच्यते। तर्हि तिङ् इति शब्देन अष्टादशानाम् एव किं तत्र प्रत्ययानां किं तत्र नामानि अधिगन्तव्यानि। तर्हि तत्र भू ल स्थाने तिङ् आदेशो भवति। तिङ् इत्यस्यापि विभागद्वयं वर्तते आत्मनेपदी परस्मैपदी च। तत्र ल परस्मैपदम् आदौ परस्मैपदी संज्ञा करणीया। ल परस्मैपदम् इति सूत्रेण तत्र प्रथमनवसंख्यकानां प्रत्ययानां संज्ञा भवति परस्मैपदी प्रत्ययाः। अन्ये ये अवशिष्टाः प्रत्ययाः सन्ति तेषां संज्ञा भवति आत्मनेपदी। अर्थात् अस्माभिः यदा लुट् लकारस्य प्रथमपुरुषस्य एकवचनस्य रूपं क्रियते तत्र अस्माभिः तत्र एतेषु अष्टादश प्रत्ययेषु तिप् प्रत्ययस्य ग्रहणं भवति। तदपि युष्माभिः पठितं तेषाम् आलोचना अत्र विधास्यते चेत् किं तत्र कक्षा दीर्घा भवति तस्मात् केवलं पुरुष एकवचने तिप् इत्यस्य ग्रहणं क्रियते परस्मैपदी अर्थे। तर्हि भूयुक्त तिप् एतादृशं रूपम् आगच्छति। अनन्तरं किञ्चित् पृथक् सूत्रम् आगच्छति स्य तसि रु लुटोः। अर्थात् लु इति शब्देन लुङ् लकार लुट् लकार च उच्यते। अनन्तरं लुट् लकार तु अस्माकम् आलोच्य एव विषयः। लुट् लकारे तथा लुट् लकार लुङ् लकार अस्ति चेत् स्य तसि अनयोः आगमो भवति। स्य प्रत्यय तासि प्रत्ययः द्विवचने तासि रूपं भवति पृथक्करणेन ह्रस्वीकारो भवति। तर्हि स्य प्रत्यय तासि प्रत्यय अनयोर् आदेशो भवति कुत्र रु लकार अर्थात् लुङ् लकार लुट् लकारे स्य इत्यस्य लुट् लकारे तासि इत्यस्य। तर्हि अत्र तासि इत्यस्य आगमो भवति। भू युक्त तासि युक्त तिप्। तर्हि एतादृशं रूपम् अस्माकम् आगच्छति। अनन्तरं तासि इति यः प्रत्ययः अस्य प्रत्ययस्य का संज्ञा भवति तद् द्रष्टव्या। पश्यन्तु किञ्चित् सूत्रमस्ति तिङ् षित् सार्वधातुकं
धातु कम, अर्थात तिंग प्रत्ययाः अर्थात तिप्तः आरभ्य महिं पर्यन्त जे 18 प्रत्ययाः भवति ते प्रत्ययाः, तथा च सित् सित् सकार शकार इथ भवति येषां ते ते सित् भवन्ति। तर्हि तिङ् प्रत्ययाः सित् प्रत्ययाश्च सार्वधातुकम् इति उच्यन्ते, सार्वधातुक संज्ञा एतेषां भवन्ति। एतदतिरिच्य अन्ये ये प्रत्ययाः धातु अधिकारे उक्ताः तेषां प्रत्ययानां संज्ञा भवति आर्धधातुकम्, आर्धधातुकम्। धातुकम्। तर्हि अत्र पश्यन्तु, तसि तसि प्रत्ययोः न तु तिङ् प्रत्ययाभ्यन्तरे तिङ् प्रत्ययः अभ्यन्तरे अन्तर्भवति, न वा अस्य सकारस्य इतो भवति। तर्हि अयं सदैव आर्धधातुकं प्रत्ययः, आर्धधातुकं प्रत्ययः। तर्हि सम्प्रति अस्माकम् अस्य संज्ञा भवति आर्धधातुकम्। कम अनन्तरम् आर्धधातुकस्य एड् बलादे किञ्चित् पृथक् सूत्रमस्ति। आर्धधातुकस्य कस्य एड् बलादे संधि भवति एड् बलादे, एड् बलादे अर्थात आर्धधातुकम् आर्धधातुकम् यदि अस्ति तर्हि प्रत्यय यदि अस्ति परे तर्हि धातोः इट् आगमो भवति, इट् आगमो भवति। अर्थात भू युक्त इट् युक्त तासी युक्त तिप् इत्थं रूपं भवति। अनन्तरम् एतेषां जानि अनुबन्धानि सन्ति तेषां लोपो भवति। यथा इट् इत्यस्य हलन्तं सूत्रानुसारे लोपो भवति, हलन्तं तेन इत्संज्ञा भवति तस्य लोपे इति लोप भवति। तासि इत्यस्य इकारस्यपि लोपो भवति। कथं न अयम् इकारः केवलम् उच्चारणार्थं, तथा च उपदेश अजन्मनासिक इति सूत्रेणोपि लोपो भवति। तथा ति इत्यस्य पकारस्यपि लोपो भवति हलन्तम् इति सूत्रेण। तर्हि एतेषां लोपो भूत्वा भू युक्त इ युक्त ता तास् युक्त ति इत्थं रूपम् आगच्छति। अनन्तरं किञ्चित् पृथक् सूत्रम् आगच्छति। सार्वधातुक अर्धधातुकाय सार्वधातुक धातुक कार्ध धातु कयोः अर्थात सार्वधातुक अर्धधातुक इति अनयोः संज्ञा अस्माभिः अधीता। सम्प्रति के सार्वधातुकाः भवन्ति के च अर्धधातुकाः भवन्ति अस्मिन् विषये अस्माकं धारणा स्पष्टा। सम्प्रति तेषां किं तत्र उपस्थितौ किं भवति तदस्माभिः पश्यते। सार्वधातुक अर्धधातुकयोः अत्र पश्यतु कयोः इति सप्तमी द्विवचनम् अस्ति। अर्थात तस्मिन् निर्दिष्टे पूर्वस्य अर्थात कयोः अनयोः द्वारा यत् कर्मं विहितम् अस्ति तत् तेषां पूर्ववर्ती स्थाने भवेत्। तर्हि सार्वधातुक अर्धधातुक प्रत्ययः यत्र अस्ति तत्र ईगन्त अङ्गस्य गुणो भवति। अस्य सूत्रस्य वृत्तौ अस्ति इयं पश्यन्तु। वृत्तौ किं तत्र सार्वधातुक अर्धधातुक प्रत्ययः यदि परे अस्ति, यदि सार्वधातुक अर्धधातुक प्रत्ययो परे अस्ति, अत्र पश्यतु इकार तत् त्यजतु इट्
अयमपि अर्धधातुक। अर्धधातुक प्रत्यय यदि परे अस्ति तर्हि धातोः ईगन्तस्य इक् अन्त इक् नाम इक् प्रत्याहारे जे वर्णाः सन्ति अर्थात् अ इ उ ण रु लु क इतः अम त्यजतु इतः आरभ्य क पर्यन्त जे वर्णाः सन्ति ते इक् प्रत्याहारस्थ वर्णाः इक् वर्णाः उच्यन्ते। तेषां वर्णानाम् उपस्थिति यदि धातुः अस्ति तर्हि तद् धातुः इगङ्ग भवति। तस्य किं भवति? गुणो भवति। उकारस्य गुणो ओकारो भवति इति जानन्ति भवन्तः। तस्मात् भो इ तास् ति इत्थं रूपं भवति। भो इ तास् ति। अनन्तरं युष्माभिः सन्धि प्रकरणस्य किञ्चित् सूत्रं स्मर्तव्यं। तत् सूत्रमस्ति एचो अय अय वाय वायावाः एचो अय वायवाः अर्थात् एचः वस्तुतः सन्धि पृथक् कृत्वा लिख्यते चेत् एचः क्रमात् आय अब आय आब एते स्युः। एचः स्थाने एच इति कथनेन के वर्णाः आगच्छन्ति न एच् प्रत्याहारे जे वर्णाः सन्ति अर्थात् ए ओ ऐ औ एते एच् वर्णाः भवन्ति। एतेषां वर्णानां स्थाने क्रमानुसारेण एतेषां चतुर्णां किं तत्र आदेशो भवति यथा संख्यमनुदेश समानम् इति नियमेन। तर्हि एकार इत्यस्य स्थाने अय, ओकार इत्यस्य स्थाने आब्, ऐकार इत्यस्य स्थाने आय, औकार इत्यस्य स्थाने आब्। तर्हि अत्र अस्माकम् अस्ति ओकार। ओकार इत्यस्य स्थाने किं भवेत्? अब आदेशो भवेत्। तर्हि भ युक्त अब युक्त इ युक्त तास् युक्त ति इत्थं रूपं भवति। अनन्तरं किञ्चित् समुच्चयः अस्माभिः क्रियते। एतेषां संयोजनं करणीयं। भबि भ अ ब इ भबि तास् ति भबि तास् ति। अनन्तरं लुट् लकारस्य कृते किञ्चित् पृथक् सूत्रं वर्तते। किं तत्र? लुट् प्रथमस्य डा डा रौ रस्। लुट् प्रथमस्य डा रौ रसः एतद् भवति सूत्रम्। लुट् प्रथमस्य डा रौ रसः अर्थात् लुट् लकारे प्रथमस्य नाम प्रथमपुरुषस्य कृते किं तत्र प्रथमपुरुषस्य जे प्रत्ययाः सन्ति तेषां कृते प्रथमवचने डा, द्विवचने रौ, बहुवचने रस् इति एतेषाम् आदेशो भवति। तर्हि अत्र अस्माभिः दृश्यते प्रथमपुरुषे किम् अस्ति? ति। तर्हि ति स्थाने कस्य आदेशो भवति? डका डा इत्यस्य। डा इत्यस्य आगमो भवति अर्थात् भबि तास्। तर्हि ति इत्यस्य स्थाने दा आदेशो भवति। भबि तास् डा इत्थं रूपं भवति। अनन्तरं पश्यतु युष्माभिः ज्ञायते एव चुटु इति किञ्चित् सूत्रमस्ति। चुटु चुटु सूत्रमस्ति।
अस्य सूत्रस्य अर्थं भवति प्रत्ययस्य आदिवर्ण यदि च वर्गस्य भवति अथवा ट वर्गस्य भवति तर्हि तस्य लोपो भवति, तस्य इत्संज्ञा भवति, तस्य लोपेन लोपो भवति। अत्र पश्यतु ड अस्ति, डकारस्तु ट वर्गस्य वर्ण ट ठ ड ढ, तर्हि ड ट वर्गस्य वर्ण, तस्मात् डकारस्य लोपः स्यात्। डकारस्य लोपः स्यात् चेत् तिष्ठति आ, तर्हि भोबि तास् युक्त आ इत्थं रूपम् आगच्छति। अनन्तरं तर्हि अत्र पश्यतु ड इत्यस्य लोपो भवति, तदस्माभिः प्रायशः यस्य वर्णस्य लोपो भवति तस्य वर्णस्य इत् इति शब्देन सप्रत्ययः परिचीयते, यथा ड इति लोप अर्थात् डित् इति उच्यते। डित् डकारस्य इत् भवति तस्मात् इति डित् इति उच्यते। डित् भवति, अत्र डकारस्य इत् भवति। तर्हि डित् भवति चेत् तत्र कः विशेषः भवति तस्मिन् विषये किञ्चित् सूत्रं वर्तते। टेः इति किञ्चित् सूत्रमस्ति। टेः सूत्रमस्ति। अस्य सूत्रस्य वृत्तिर्भवति डित् परस्य भस्य टेः लोपः स्यात्। डित् परस्य भस्य टेः लोपः स्यात्। वस्तुतः अत्र टी भ टेः ट, भ इति भसंज्ञा विधेयक जः विषयः, ट इति ट संज्ञा विधायक अंशः। तत्तु युष्माभिः संज्ञा प्रकरणे अधीतः भ विषये तथा च ट विषये। यचिभम् इति सूत्रेण यत्र परवर्ती प्रत्यये यदि यकार अथवा अच् वर्ण अस्ति तदपि केषुचित् स्थलेषु अतिक्रम्य तत्र भ संज्ञा भवति, अनन्तरं ट अच अन्तादि टी अनेन प्रकारेण सूत्रमस्ति टी इत्यस्य। तर्हि अच् अन्तादि टी अर्थात् अस्य अर्थो भवति अन्त अच् वर्ण जस्य पूर्वे अस्ति, जस्य आदौ अस्ति स टी संज्ञा भवति। अर्थात् अत्र अस्माभिः यदि विभागः क्रियते त युक्त अस्, अयं ज अस् अंश तस्य नाम भवति टी। अच् अन्तादि टी, अच् अन्त सर्ववर्ण जस्य आदि स च टी संज्ञा भवति। तर्हि अस् भवति अत्र टी संज्ञा विहित अंश अग्रे अस्ति। तर्हि डी जस्य लोपो भवति, परवर्तिनि स्थले डी जस्य अस्ति तस्य लोपो यदि भवति तर्हि भ इत्यस्य भ संज्ञा पूर्वपदं भवति, तद् यचिभम् इति सूत्रेण भ संज्ञक अंश तत्तु अत्र त्यज्यतां। भ संज्ञकस्य अंगस्य किं भवति टी लोपो भवति। अत्र भ संज्ञा न भूत्वा अपि यतः डित् भवति, डकारस्य इत् भवति, तस्मात् टे इति अंशस्य लोपो भवति। टे इति अंशस्य लोपो भवति चेत् अस्माकम् आगच्छति भोपि युक्त त युक्त आ, अर्थात् अस्माकं रूपो आगच्छति भविता। तर्हि भविता रूपम् अस्माकं सिद्धम्। अस्य प्रयोगः भवति कुत्र न अद्यतन भविष्यत् अतिक्रम्य अन्यत्र भविष्यत् अर्थे अस्य लकारस्य प्रयोगः भवति। अर्थात् यदि अस्माभिः उच्यते टुमोरो इट विल रेन, टुमोरो इट विल रेन, देन तदा अस्माभिः वक्तुं शक्यते संस्कृतेन श्वः वर्षा भविता।
अस्तु, एतावत् अस्माकं लुट् लकारस्य प्रथमपुरुष एकवचनस्य रूपं सिद्धम्। अग्रे अस्माभिः एतेषाम् अन्यानि यानि रूपाणि भवन्ति, अर्थात् प्रथमपुरुषस्य द्विवचने कीदृशं रूपं भवति, बहुवचने कीदृशं रूपं भवति, अनन्तरं मध्यमपुरुषे प्रथमपुरुषे अग्रे अस्माभिः किं तत्र अधिष्यते तस्मिन् विषये। अद्य एतावदेव वस्तु, परस्मिन् कक्षायाम् अस्माभिः द्विवचन विषये अधिष्यते। धन्यवादः।